नमस्काराः सुहृदः। विगते पाठे भदि कल्याणे सुखे च इति धातोः सर्वेषु लकारेषु रूपाणि निगदितानि। अग्रे अद्य मदि स्तुति मोद मद स्वप्न कांति गतिषु अस्य धातोः प्रयोगाः रूपाणि वक्तव्यानि। अस्य धातोः ये अर्थाः सन्ति ते सर्वेपि अर्थाः दिवादे यः प्रथमः धातुः दिवु धातुः तस्यापि सन्ति। तत्र केचन अर्थाः इतः अधिकाः सन्ति। दिवु क्रीडा विजिगीषा व्यवहार द्युति। अग्रे स्तुति मोद मद स्वप्न कांति गतिषु षट् अर्थाः उभयत्र सन्ति। तत्र चत्वारः अर्थाः अधिकाः सन्ति। क्रीडा विजिगीषा व्यवहार द्युतयः। मदि इत्यपि इदित् धातुः वर्तते। इदित्वात् नुमागमो भवति। अनुस्वारे परसवर्णे मंद इति धातुः जायते। अस्य मंद धातोः अर्थाः सन्ति स्तुतिः गुणसंकीर्तनम्, मोदः प्रहर्षः सन्तोषः, मदः गर्वः, स्वप्नः शयनं, कान्तिः दीप्तिर्वा इच्छा वा, गतिः गमनम्। एतेषु अर्थेषु अस्य प्रयोगः भवति। इदानीं लटि रूपाणि वक्तव्यानि। मंदते मंदेते मंदन्ते मंदसे मंदेथे मंदध्वे मंदे मंदावहे मंदामहे। लिटि ममन्दे अत्र एत्वाभ्यास लोपौ न भवतः यतो हि नकार दकार संयोगः वर्तते। अतः असंयुक्त हल मध्यस्थः अत्र अकारः नास्ति। अतः लिटि रूपाणि सन्ति ममन्दे ममन्दाते ममन्दिरे ममन्दिषे ममन्दाते ममन्दिध्वे ममन्दे ममन्दिवहे ममन्दिवहे। लुटि मंदिता मंदितारौ मंदितारः मंदितासे मंदितासाथे मंदिताध्वे मंदिताहे मंदितास्वहे मंदितास्महे। लृटि मंदिष्यते मंदिष्येते मंदिष्यन्ते मंदिष्यसे मंदिष्येथे मंदिष्यध्वे मंदिष्ये मंदिष्यावहे मंदिष्यामहे। लोटि मंदताम मंदेताम मंदन्ताम मंदस्व मंदेताम मंदध्वम मंदै मंदावहै मंदामहै। लङि अमन्दत अमन्देताम अमन्दन्त अमन्दथा अमन्देथाम अमन्दध्वम अमन्दे अमन्दावहि अमन्दामहि। विधिलिङि मंदेत मंदेयाताम मंदेरन् मंदेथाः मंदेयाताम मंदेध्वम मंदेय मंदेवहि मंदेमहि। आशीर्लिङि मंदिशीष्ट मंदिशीयास्ताम मंदिशीरन् मंदिशीष्ठाः मंदिशीयास्थाम मंदिशीध्वम मंदिशीय मंदिशीवहि मंदिशीमहि। लुङि अमन्दिष्ट अमन्दिशाताम अमन्दिशत अमन्दिष्ठाः अमन्दिशाथाम अमन्दिध्वम अमन्दिध्वम अमन्दिषि अमन्दिष्वहि अमन्दिष्महि। लृङि अमन्दिष्यत अमन्दिष्येताम अमन्दिष्यन्त अमन्दिष्यथाः अमन्दिष्येथाम अमन्दिष्यध्वम अमन्दिष्ये अमन्दिष्यावहि अमन्दिष्यामहि। अग्रे धातुः अस्ति स्पदि किंचित् चलने। अत्यन्तं शनैः शनैः यच्चलनं कंपनं तस्मिन् अर्थे अयं धातुः वर्तते। इदित्वस् वर्तते इदित्वात् नुं भवति।
मित्वात् अन्त्यात् अचः परो भवति नकारस्य अनुस्वारे परसवर्णे पुनः नकारो भवति तर्हि स्पंद धातोः लटि स्पंदते स्पंदेते स्पंदन्ते स्पंदसे स्पंदेते स्पंदद्वे स्पंदे स्पंदावहे स्पंदामहे अत्र शरपूर्वकः खय वर्तते शर सकारः तत्पूर्वकः खय पकारः लिटि अभ्यासे पकारः शिष्यते आदि सकारः लुप्यते अतः लिटि रूपाणि सन्ति पस्पन्दे पस्पन्दाते पस्पन्दिरे पस्पन्दिशे पस्पन्दाथे पस्पन्दिद्वे पस्पन्दे पस्पन्दिवहे पस्पन्दिमहे लुटि स्पंदिता स्पंदितारौ स्पंदितारः स्पंदितासे स्पंदितासाथे स्पंदिताद्वे स्पंदिताहे स्पंदितास्महे स्पंदितास्महे लिटि स्पंदिष्यते स्पंदिष्येते स्पंदिष्यन्ते स्पंदिष्यसे स्पंदिष्येथे स्पंदिष्यद्वे स्पंदिष्ये स्पंदिष्यावहे स्पंदिष्यामहे लोटि स्पंदताम स्पंदेताम स्पंदन्ताम स्पंदस्व स्पंदेताम स्पंदध्वम स्पंदै स्पंदावहै स्पंदामहै लङि अस्पंदत अस्पंदेताम अस्पंदन्त अस्पंदथा अस्पंदेताम अस्पंदध्वम अस्पंदे अस्पंदावहि अस्पंदामहि विधिलिंगि स्पंदेत स्पंदेयाताम स्पंदेरन् स्पंदेथाः स्पंदेयाताम स्पंदेध्वम स्पंदेय स्पंदेवहि स्पंदेमहि आशीर्लिंगि स्पंदिशिष्ट स्पंदिशीयास्ताम स्पंदिशीरन् स्पंदिशिष्ठाः स्पंदिशीयास्ताम स्पंदिशीध्वम स्पंदिशीय स्पंदिशीवहि स्पंदिशीमहि लुङि अस्पंदिष्ट अस्पंदिशाताम अस्पंदिशत अस्पंदिष्ठाः अस्पंदिशाथाम अस्पंदिध्वम अस्पंदिध्वम अस्पंदिशि अस्पंदिष्वहि अस्पंदिष्महि लृङि अस्पंदिष्यत अस्पंदिष्येताम अस्पंदिष्यन्त अस्पंदिष्यथाः अस्पंदिष्येताम अस्पंदिष्यध्वम अस्पंदिष्ये अस्पंदिष्यावहि अस्पंदिष्यामहि अग्रे धातुरस्ति क्लिदि परिदेवने परिदेवनम नाम शोकः अतीतम भूतम स्मृत्वा यह क्लेशः जायते स क्लेशः एव परिदेवनम उच्यते अयं धातुः सकर्मकः अस्ति अतएव सकर्मकस्य उदाहरणं दत्तम् अस्ति क्लिन्दते चैत्रम् अर्थात गतम अतीतम चैत्रम स्मृत्वा स्मृत्वा क्लिन्दते अर्थात क्लिश्नाति क्लेशम शोकम अनुभवति इत्यर्थः यदि त्वात्नुमागमे क्लिन्द इति धातुरस्ति तस्य क्लिन्द धातोः रूपाणि लटि क्लिन्दते क्लिन्देते क्लिन्दन्ते क्लिन्दसे क्लिन्देते क्लिन्दद्वे क्लिन्दे क्लिन्दावहे क्लिन्दामहे लिटि क्लिन्द इत्यस्य द्वित्वे अभ्यासे हलादिशेषे ककारस्य चुत्वे चकारे चकारस्य चर्त्वे चकारे चिक्लिन्दे इति रूपं जायते लिटि रूपाणि सन्ति चिक्लिन्दे चिक्लिन्दाते चिक्लिन्दिरे चिक्लिन्दिशे चिक्लिन्दाथे चिक्लिन्दिद्वे चिक्लिन्दे चिक्लिन्दिवहे चिक्लिन्दिमहे लुटि क्लिन्दिता क्लिन्दितारौ क्लिन्दितारः क्लिन्दितासे क्लिन्दितासाथे क्लिन्दिताद्वे क्लिन्दिताहे क्लिन्दितास्महे क्लिन्दितास्महे लिटि क्लिन्दिष्यते क्लिन्दिष्येते क्लिन्दिष्यन्ते क्लिन्दिष्यसे क्लिन्दिष्येते क्लिन्दिष्यद्वे
क्लिन्दिष्ये क्लिन्दिष्यावहे क्लिन्दिष्यामहे लोटी क्लिन्दतां क्लिन्देतां क्लिन्दन्तां क्लिन्दस्व क्लिन्देतां क्लिन्दध्वं क्लिन्दै क्लिन्दावहै क्लिन्दामहै लङि अक्लिन्दत अक्लिन्देताम् अक्लिन्दन्त अक्लिन्दथा अक्लिन्देताम् अक्लिन्दध्वम् अक्लिन्दे अक्लिन्दावहि अक्लिन्दामहि विधिलिङि क्लिन्देत क्लिन्देयाताम् क्लिन्देरन् क्लिन्देथा क्लिन्देयाताम् क्लिन्देध्वम् क्लिन्देय क्लिन्देवहि क्लिन्देमहि आशीर्लिङि क्लिन्दिशिष्ट क्लिन्दिशीयास्तां क्लिन्दिशीरन् क्लिन्दिशिष्ठाः क्लिन्दिशीयास्तां क्लिन्दिशीध्वम् क्लिन्दिशीय क्लिन्दिशीवहि क्लिन्दिशीमहि लुङि अक्लिन्दिष्ट अक्लिन्दिशाताम् अक्लिन्दिशत अक्लिन्दिष्ठाः अक्लिन्दिशाताम् अक्लिन्दिध्वम् अक्लिन्दिध्वम् अक्लिन्दिशी अक्लिन्दिष्वहि अक्लिन्दिष्महि लृङि अक्लिन्दिष्यत अक्लिन्दिष्येताम् अक्लिन्दिष्यन्त अक्लिन्दिष्यथाः अक्लिन्दिष्येताम् अक्लिन्दिष्यध्वम् अक्लिन्दिष्ये अक्लिन्दिष्यावहि अक्लिन्दिष्यामहि मुद हर्षे अयं धातुः इदित् नास्ति अन्त्य अकारः अनुदात्तः इति संज्ञकः अस्ति अतः अस्य नुमागमो न भवति मुद इत्यस्य उपधायाम् उकारः वर्तते एक अतः शपि परे उकारस्य लघुपद गुणो भवति तर्हि लटि रूपाणि भवन्ति मोदते मोदेते मोदन्ते मोदसे मोदेते मोदद्वे मोदे मोदावहे मोदामहे लिटि मुमुदे मुमुदाते मुमुदिरे मुमुदिशे मुमुदाते मुमुदिद्वे मुमुदे मुमुदिवहे मुमुदिमहे लिटि लुटि लुटि मोदिता मोदितारौ मोदितारः मोदितासे मोदितासाते मोदिताद्वे मोदिताहे मोदितास्महे मोदितास्महे लिटि मोदिष्यते मोदिष्येते मोदिष्यन्ते मोदिष्यसे मोदिष्येते मोदिष्यद्वे मोदिष्ये मोदिष्यावहे मोदिष्यामहे लोटि मोदताम् मोदेताम् मोदन्ताम् मोदस्व मोदेताम् मोदध्वम् मोदै मोदावहै मोदामहै लङि अमोदत अमोदेताम् अमोदन्त अमोदथा अमोदेताम् अमोदध्वम् अमोदे अमोदावहि अमोदामहि विधिलिङि मोदेत मोदेयाताम् मोदेरन् मोदेथा मोदेयाताम् मोदेध्वम् मोदेय मोदेवहि मोदेमहि आशीर्लिङि मोदिशिष्ट मोदिशीयास्ताम् मोदिशीरन् मोदिशिष्ठा मोदिशीयास्ताम् मोदिशीध्वम् मोदिशीय मोदिशीवहि मोदिशीमहि लुङि अमोदिष्ट अमोदिशाताम् अमोदिशत अमोदिष्ठाः अमोदिशाताम् अमोदिध्वम् अमोदिध्वम् अमोदिषि अमोदिष्वहि अमोदिष्महि लृङि अमोदिष्यत अमोदिष्येताम् अमोदिष्यन्त अमोदिष्यथा अमोदिष्येताम् अमोदिष्यध्वम् अमोदिष्ये अमोदिष्यावहि अमोदिष्यामहि अग्रे दद दाने दाने अर्थे दाने अर्थे धातुः वर्तते दद अयमपि अन्त्ये अकारस्य इत्वात् अनुदात्तेत्वात् आत्मनेपदी वर्तते अतः लटि रूपाणि भवन्ति ददते ददेते ददन्ते ददसे ददेथे ददध्वे ददे ददावहे ददामहे लिटि एत्वाभ्यास लोप निषेधार्थम अत्र सूत्रमस्ति अतः एक हल मध्ये नादेशादेर लिटि इत्यनेन सूत्रेण लिटि लकारे असंयुक्त हल मध्यस्थस्य अकारस्य एत्वम् अभ्यासस्य लोपश्च प्राप्तः
तन्निषिध्यते। अनेन सूत्रेण सूत्रमस्ति न शशददवादि गुणानाम् पदद्वयम् अस्ति सूत्रे न इति अव्ययम् शशददवादि गुणानाम् इति समस्तं षष्ठी बहुवचनान्तं पदम्। अत्र द्वन्द्वः समासो वर्तते। शशश्च ददश्च वादिश्च गुणश्च इति शशददवादि गुणाः तेषां शशददवादि गुणानाम्। अत्र या षष्ठी वर्तते सा अवयवावयविभाव संबंधे वर्तते। अतः एक हल मध्ये नादेशादेर लिटि इति सूत्रात् अतः इति पदम् अनुवर्त्यते। यथा तत्र घसोरेद्धावभ्यास लोपश्च इति सूत्रात् एत इति पदम् अनुवर्त्यते, अभ्यास लोपश्च इति अनुवर्त्यते, तथैव अत्रापि अनुवर्त्यते। न इति पदम् अत्र अस्त्येव। अतः सूत्रस्य अर्थो भवति शशेः यः अवयवः अकारः, ददेः अवयवः यः अकारः, वादीनां धातूनाम् अवयवः यः अकारः, किंच गुणः। अत्र गुणशब्देन गुणः यः अकारः एतादृशः अर्थः विधातुं न शक्यते। यतोहि सर्वोऽपि अकारः जगति गुणः अस्ति। अकारः ह्रस्वः यः अकारः स सर्वोऽपि गुणसंज्ञकः अस्ति। अदेन गुणः इति सूत्रेण अकारस्य गुणसंज्ञा भवति। सा गुणसंज्ञा तद्भावितानाम् अतद्भावितानां च सर्वेषाम् अकाराणां भवति। तद्भावितः अर्थात गुणशब्देन भावितः। गुणादेश विधानेन यः अकारः जायते सः अकारोऽपि गुणसंज्ञकः, किंच यः अतद्भावितः गुणादेशं विना स्वाभाविकः प्राकृतिकः औपदेशिकः यः अकारः सोऽपि गुणः अस्ति। यदि अत्र गुणशब्देन गुणसंज्ञकानाम् अकाराणां ग्रहणं क्रियते तर्हि तु अकार मात्रस्य हेतु निषेधः अनेन स्यात्। तदा अकारस्य हेतु विधानम् एव व्यर्थं जायेत। अतः एक हल मध्ये इति सूत्रेण किं भवति? अकारस्य हेत्वं भवति। अनेन सूत्रेण किं क्रियते? तस्य अकारस्य हेतु निषेधः क्रियते। तर्हि किमर्थं हेतु विधानम्? किंच अत्र सूत्रे एव शश दद वादी येषाम् अपि पृथक् ग्रहणं व्यर्थं स्यात्। ददः इत्यत्र यः अकारः सोऽपि गुणः, शश इत्यत्र यः अकारः सोऽपि गुणः, वादीनां धातूनाम् अवयवः यः अकारः सोऽपि गुणः एव। अतः गुणशब्देन अत्र कश्चन विशेषः अर्थः ग्राह्यः। सः अर्थः कः इति व्याख्यायां स्वयं वृत्तिकारो लिखति। शशेर ददेर वकारादीनां गुणशब्देन भावितस्य च यः अकारः। गुणः इत्यस्य अर्थः गुणशब्देन भावितः, तस्य अवयवः यः अकारः। एतादृशे अर्थे कृते सति संगतिर्जायते। सर्वे अकाराः गुणशब्देन भाविताः न सन्ति। बहवः अकाराः स्वाभाविकाः प्राकृतिकाः सन्ति, औपदेशिकाः सन्ति। अद धातोः अकारः औपदेशिकः, शपः अकारः औपदेशिकः, शनः अकारः औपदेशिकः। किंच बहवः अकाराः गुणशब्देन भाविताः भवन्ति। यथा कृष्णर्धे तवलकारः इत्यत्र यः अकारः सः गुणशब्देन भावितस्य अर इत्यस्य कृष्णर्धे इत्यत्र तवलकारः इत्यत्र अल इत्यस्य अवयवः अस्ति। तादृशः एव अकारः अत्र ग्राह्यः।
कीदृशः गुणशब्देन भावितः यः आदेशः गुणशब्देन गुणादेश विधानेन निष्पन्नः यह वर्ण समुदायः अर इति वा अल इति वा अथवा परंपरया अर अल इति तो साक्षात् गुणशब्देन विधीयते परंपरया अपि गुणशब्देन भावितः आदेशः ग्राह्यः यथा लू धातोः उकारस्य गुणः ओकारो भवति अतस्य अचि परे अवादेशो भवति तशोपि गुणशब्देन भावितः गुणशब्देन भावितः उ इत्यस्य ओकारः अतस्य ओकारस्य अवादेशे कृते अव इति यद् रूपं तदपि गुणशब्देन परंपरया भावितम् एव तस्यापि अवयवः अकारः अत्र गृह्यते अर्थः अवगतः अतः गुणः इत्यस्य अर्थः कृतः गुणशब्देन भावितस्य साक्षात् भावितस्य वा परंपरया भावितस्य वा यः अवयवः अकारः अवयवः कथं गुणस्तु भवति ऋकारस्य स्थाने रप्रत्वेन अर तस्य अवयवः अकारः यत्र ऋकारः अस्ति स्थाने तत्र लपर्तया गुणः भवति अल तस्य अवयवः भवति अकारः एवमेव यत्र उकारस्य ओकारो गुणः तस्य अचि अवादेशः तत्र अव इत्यस्य गुणशब्देन भावितस्य अवयवः भवति अकारः तादृशस्य अकारस्यापि एत्वनिषेधः अनेन सूत्रेण क्रियते एवं च अस्य सूत्रस्य अर्थो भवति शशेः ददेः वकारादीनां धातूनां गुणशब्देन भावितस्य च अवयवः यः अकारः अवयवः इत्यस्य अन्वयः सर्वत्र कार्यः शशेः अवयवः यः अकारः ददेः अवयवः यः अकारः वकारादीनां धातूनां अवयवः यः अकारः अगुणशब्देन भावितस्य यः अवयवः अकारः तस्य अकारस्य एत्वाभ्यासलोपौ न भवतः अत्र सूत्रे दद धातोः ग्रहणम् अस्ति अतः दद धातोः इति एत्वाभ्यास लोप निषेधः क्रियते एकं रूपं साधनीयं दद धातोः लिति प्रथम पुरुषैक वचने तादेशे तस्य स्थाने एषादेशे दद ए इत्यत्र धातोर्द्वित्वे दद दद ए पूर्वस्य अभ्यास संज्ञायां तत्र हलादिशेषे द दद ए इत्यस्याम् अवस्थायाम् अत एक हल मध्ये आदेशादेर लिटि अनेन सूत्रेण अत्र असंयुक्तयोः द्वयोः दकारयोः मध्ये स्थितः यः अकारः तस्य अकारस्य स्थाने एकारादेशः अभ्यासस्य द शब्दस्य लोपश्च प्राप्नोति तस्य निषेधः अनेन सूत्रेण क्रियते न शश दद वादि गुणानां निषेधे कृते एत्वाभ्यास लोपा भावे द दद ए वर्ण सम्मेलने द ददे इति रूपं सिद्ध्यति एवं च लिटि रूपाणि भवन्ति दददे दददाते दददिरे दददिशे दददाते दददिद्वे दददे दददिवहे दददिमहे लुटि ददिता ददितारौ ददितारः ददितासे ददितासाते ददिताद्वे ददिताहे ददितास्महे ददितास्महे लृटि ददिश्यते ददिश्येते ददिश्यन्ते ददिश्यसे ददिश्येते ददिश्यद्वे ददिश्ये ददिश्यावहे ददिश्यामहे लोटि ददतां ददेतां ददन्तां ददस्व ददेतां ददध्वं ददै ददावहै ददामहै लङि अददत अददेताम् अददन्त अददथाः अददेताम् अददध्वम् अददे अददावहि अददामहि विधिलिङि ददेत ददेयातां ददेरन् ददेथाः ददेयातां ददेत्वं ददेय ददेवहि ददेमहि आशीर्लिङि ददिशिष्ट ददिशीयास्तां ददिशीरन्
ददिशिष्ठा ददिशीयास्थाम ददिशीध्वम ददिशीय ददिशीवहि ददिशीमहि लुङि अददिष्ट अददिशाताम अददिशत अददिष्ठा अददिशाताम अददिध्वम अददिध्वम अददिशि अददिष्वहि अददिष्महि लृङि अददिश्यत अददिश्येताम अददिश्यन्त अददिश्यथाः अददिश्येताम् अददिश्यध्वम् अददिश्ये अददिश्यावहि अददिश्यामहि एवं रूपाणि साधितानि। अग्रे धातु अस्ति श्वद स्वर्द आस्वादने। अयम अनुभवे सकर्मकः रुचौ अकर्मकः। आस्वादनम इत्यस्य अर्थः अनुभवः अपि भवति रुचिः अपि भवति। यदि अनुभवः अर्थः अस्ति तर्हि सकर्मकोऽयं धातुः, यदि रुचिः अर्थः अस्ति तर्हि अकर्मकोऽयं धातुः। अत्र प्रथमः श्वद इति धातुः शोपदेशः वर्तते। उपदेशे आदिः षकारः मूर्धन्यः वर्तते। तस्य मूर्धन्यस्य षकारस्य स्थाने दन्त्यादेशः क्रियते अनेन सूत्रेण। सूत्रमस्ति धात्वादेः शः सः। धात्वादेः इत्यत्र षष्ठ्येकवचनं, शः इत्यत्रापि षष्ठ्येकवचनं, अग्रे सः इत्यत्र प्रथमैकवचनं। व्याख्यानात् समानं रूपं शः सः इति, तत्र शः इति षकारात् व्यञ्जनात् षष्ठ्येकवचनं, सः इत्यत्र अकारान्तात् स इति शब्दात् प्रथमैकवचनं। किं भवति अनेन सूत्रेण? धात्वादेः, धातोः आदिः धात्वादिः, तस्य धात्वादेः अर्थात धातोः आदेः। कस्य? शस्य। धातोः आदिः यः मूर्धन्यः षकारः, तस्य षकारस्य स्थाने अनेन सूत्रेण किं क्रियते? सः सकारादेशः, दन्त्यादेशः क्रियते। मूर्धन्यस्य षकारस्य स्थाने दन्त्यः सकारः आदेशः क्रियते। प्रथमः धातुः वर्तते शोपदेशः। तत्र धातोः आदिः षकारः मूर्धन्यः वर्तते, तस्य स्थाने धात्वादेः शः इति सूत्रेण दन्त्यः आदेशः कृतः। आदेशे कृते धातुः भवति स्वद इति। तस्य धातोः रूपाणि चालनीयानि। लटि स्वदते स्वदेते स्वदन्ते स्वदसे स्वदेथे स्वदध्वे स्वदे स्वदामहे स्वधामहे। लिटि स्वद इत्यस्य द्वित्वे कृते हलादिशेषे पूर्वः आदिः सः अस्ति, किन्तु तस्मात् परः खय नास्ति, अतः शर्पूर्वः खयः इति सूत्रं न प्रवर्तते। हलादिः शेषः इत्यनेन आदिः हल सकारः एव शिष्यते, वकारः लुप्यते। तर्हि लिटि रूपं भवति सस्वदे सस्वदाते सस्वदिरे सस्वदिशे सस्वदाते सस्वदिध्वे सस्वदे सस्वदिवहे सस्वदिमहे। लुटि स्वदिता स्वदितारौ स्वदितारः स्वदितासे स्वदितासाते स्वदिताध्वे स्वदिताहे स्वदितास्महे स्वदितास्महे। लिटि स्वदिष्यते स्वदिष्येते स्वदिष्यन्ते स्वदिष्यसे स्वदिष्येते स्वदिष्यध्वे स्वदिष्ये स्वदिष्यावहे स्वदिष्यामहे। लोटि स्वदतां स्वदेतां स्वदन्तां स्वदस्व स्वदेतां स्वदध्वं स्वदै स्वदावहै स्वधामहे। लङि अस्वदत अस्वदेताम् अस्वदन्त अस्वदथा अस्वदेताम् अस्वदध्वम् अस्वदे अस्वदावहि अस्वदामहि। विधिलिङि स्वदेत स्वदेयातां स्वदेरन्
स्वदेथा स्वदेयाताम स्वदेध्वम स्वदेया स्वदेवहि स्वदेमहि आशीर्लिंगी स्वदिशिष्ट स्वदिशीयास्ताम स्वदिशीरन स्वदिशिष्ठा स्वदिशीयास्ताम स्वदिशीध्वम स्वदिशीय स्वदिशीवहि स्वदिशीमहि लुंगी अस्वदिष्ट अस्वदिशाताम अश्वदिशत अस्वदिष्ठा अस्वदिशाताम अस्वदिध्वम अश्वदिध्वम अश्वदिशी अस्वदिष्वहि अस्वदिष्महि लृङि अस्वदिष्यत अस्वदिष्येताम अस्वदिष्यन्त अस्वदिष्यथा अस्वदिष्येताम अस्वदिष्यध्वम अस्वदिष्ये अस्वदिष्यावहि अस्वदिष्यामहि एवमेव स्वर्ध धातु स्वर्धते स्वर्धेते स्वर्धन्ते स्वर्धसे स्वर्धेते स्वर्धद्वे स्वर्धे स्वर्धावहे स्वर्धामहे इति लटि रूपाणि लिटि सस्वर्धे सस्वर्धाते सस्वर्धिरे सस्वर्धिषे सस्वर्धाते सस्वर्धिद्वे सस्वर्धे सस्वर्धिवहे सस्वर्धिमहे लुटि स्वर्धिता स्वर्धितारौ स्वर्धितारः स्वर्धितासे स्वर्धितासाते स्वर्धिताद्वे स्वर्धिता हे स्वर्धितास्महे स्वर्धितास्महे लृटि स्वर्धिष्यते स्वर्धिष्येते स्वर्धिष्यन्ते स्वर्धिष्यसे स्वर्धिष्येते स्वर्धिष्यद्वे स्वर्धिष्ये स्वर्धिष्यावहे स्वर्धिष्यामहे लोटि स्वर्धताम स्वर्धेताम स्वर्धन्ताम स्वर्धस्व स्वर्धेताम स्वर्धध्वम स्वर्धै स्वर्धावहे स्वर्धामहे लंगी अस्वर्धत अस्वर्धेताम अस्वर्धन्त अस्वर्धथा अस्वर्धेताम अस्वर्धध्वम अस्वर्धे अस्वर्धावहि अस्वर्धामहि विधिलिंगी स्वर्धेत स्वर्धेयाताम स्वर्धेरन स्वर्धेथा स्वर्धेयाताम स्वर्धेध्वम स्वर्धेया स्वर्धेवहि स्वर्धेमहि आशीर्लिंगी स्वर्धिशिष्ट स्वर्धिशीयास्ताम स्वर्धिशीरन स्वर्धिशिष्ठा स्वर्धिशीयास्ताम स्वर्धिशीध्वम स्वर्धिशीय स्वर्धिशीवहि स्वर्धिशीमहि लुङि अस्वर्धिष्ट अस्वर्धिशाताम अस्वर्धिशत अस्वर्धिष्ठा अस्वर्धिशाताम अस्वर्धिध्वम अस्वर्धिध्वम अस्वर्धिषि अस्वर्धिष्वहि लृङि अस्वर्धिष्यत अस्वर्धिष्येताम अस्वर्धिष्यन्त अस्वर्धिष्यथा अस्वर्धिष्येताम अस्वर्धिष्यध्वम अस्वर्धिष्ये अस्वर्धिष्यावहि अस्वर्धिष्यामहि सात पदाद्यो इति षत्व निषेधः अनुस्वदते स्वदते इत्यत्र अनु इति उपसर्ग योगे अनु इत्यत्र इण उकारः तस्मात् परः यः आदेश रूपः सकारः तस्य षत्वं प्राप्तम् आदेश प्रत्यययोः इत्यनेन तस्य षत्वस्य निषेधः क्रियते सात पदाद्योः इति सूत्रेण सातेः प्रत्ययावयवस्य सातेः प्रत्ययावयव सकारस्य सातेः प्रत्ययस्य अवयवः यः सकारः तस्य इत्यर्थः सातिः प्रत्ययः अस्ति तस्य अवयवः यः सकारः तस्य मूर्धन्यादेशो न भवति एवमेव पदादिः यः सकारः पदस्य आदिः पदादिः तस्य सकारस्यापि मूर्धन्यादेशो न भवति तत्र स्वदते इति तिङन्तं पदमस्ति तस्य आदिः सकारः आदेश रूपः वर्तते अतः तस्य सकारस्य षत्वं न भवति षात् पदाद्यो इत्यनेन निषेधो भवति अतः दन्त्यः एव सकारः तिष्ठति यथा स्वदते इत्यत्र तथैव अनुस्वदते इत्यत्रापि अनुस्वदते इत्यादीनि रूपाणि सर्वाणि उक्तानि एव अत्रैव पाठविरामो भवतु अग्रे ऊर्ध इत्यादीनां धातूनां रूपाणि अग्रिमे पाठे वक्ष्यन्ते। ओम शांति शांति शांति।